तस्वसवसः संवृधं विषादाढ्यं पशुगमस्ताक्चक्रे भयान् अरण्यगमाचिः तस्माद्यास्तारुतः विषस्समाञ्जिरे छन्दगृतिरे तस्माद्याजस्तास्माद्जायतः तस्मयन्तके चोपयादातः ॐ गाभज्जिरे तस्मात् जातः अजावः चित्तपुरुषं व्यादधोदतीधा व्यकल्पयानुकं किमस्यं का बाहुः का उर्वजतिः ब्रह्मणस्य मुखम् आसीत् बाहुराजन्नगतः भूरदस्य विदृश्यवद्यं शुद्धजातः चन्द्रमानसो जातः चक्षोः वहन्तम् आदित्यवर्णं तमसस्वपारेः सर्वाणि रूपाणि कबलीकृतमण्डमण्डलाय नमः, जितेन्द्रियाय नमः, रामसुग्रीवसन्दात्रे नमः, महारावणमर्दनाय नमः, स्फटिकपाय नमः, वागधीशाय नमः, वयभक्तिमण्डिताय नमः, चतुर्भवे नमः, वीरबन्धवे नमः, महात्मने नमः, भक्तवत्सलाय नमः, सञ्जीवनगात्रे नमः, शिचये नमः, वाग्मे नमः, गुणव्रताय नमः, ॐ कालमे प्रमदनाय नमः, हरिमर्कट मर्कटाय नमः, धान्ताय नमः, शान्ताय नमः, प्रसन्नात्मने नमः, गणमधौर्दे नमः, योगिने नमः, रामकथालोलाय नमः, सीताङ्क्षमण्डि।